नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यस्य निश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। विस्तृतव्याख्यानेन अस्माकं ज्ञानाभिवृद्धिर्भवतु इति रामहंस सद्गुरूणाम् आशिषा अनुग्रहेण च संकल्पितायां चाल्यमानायां व्याख्यानमालायां सायणाचार्यकृतभाष्यस्य उपोद्घात भागे बहवः अर्थाः दृष्टाः अस्माभिः। वेदप्रामाण्यं, मंत्रप्रामाण्यं, ब्राह्मणभागस्य प्रामाण्यं, तदनु अध्ययनविधेः अर्थः अक्षरग्रहणान्तम् अध्ययनम् उत रसज्ञानान्तम् इति दृष्ट्वा विचारितः। तदनु अर्थज्ञानं च आन्तरीयकम् इति बोधकतया अर्थज्ञाने प्रवर्तकाः विधेयः, अर्थज्ञस्तुतिरूपाः मन्त्राश्च दृष्टाः। तत्रैव मध्ये इदमागतं मंत्रं यः पठति एवं मंत्रार्थं यः वेत्ति इति वेदनफलम् अस्ति। विद्याप्रशंसा इति सूत्रेण वेदनफलानां प्रशंसारूपत्वम् अर्थवादत्वम् उक्तं खलु इति चेत् वेदनफलानाम् अर्थवादत्वम् अस्ति एव, किन्तु अविद्यमानता नास्ति। अविद्यमानं फलं तत्र उच्यते इति न, विद्यमानमेव फलं प्रशस्यते तत्र इत्यतः अर्थवादत्वे सत्यपि अविद्यमानमजरं नास्ति इत्युक्तम्। अतः यथा हवा अग्निर्देवानाम् अन्नादः एवं हवा एष मनुष्याणां भवति एतेन हविषा यजते यौ चैनमेवं वेद यौ चैन देवं वेद इति वेदनफलमपि दृष्टम्। वेदनफलस्य तु अर्थवादत्वम् उक्तं खलु चेत् वेदनफलं विद्यमानमेव उच्यते, अविद्यमानं नोच्यते इत्युक्तम्। यद्येवं सति ततः प्राग् इयम् आशंका कृतैव अस्ति, सापि शंका पुनः क्रियते, किन्तु समाधानं तु उत्तरोत्तरत्वात् नोच्यते तत्रैव ग्रन्थे। न च वेदनमात्रेण फलसिद्धौ अनुष्ठानवैयथ्यम् इति शङ्कनीयम्। यौचैनमेवं वेद इत्यादिभिः वेदनमात्रेण तादृशं फलं लभ्यते चेत् तर्हि अनुष्ठानं व्यर्थं स्यात्। ज्ञानादेव तादृशफलावाप्तौ
इति शङ्का एवं न शङ्कनीयं यतः अस्याः शङ्कायाः उत्तरं दत्तमस्ति। कथम्? उदाहृतं च अत्र जैमिनिसूत्रं फलस्य कर्मनिष्पत्तेः तेषां लोकवत् परिमाणतः सारतो वा फलविशेषस्य। कर्मनिष्पत्तेः फलस्य कर्मणा निष्पद्यमानस्य फलस्य तेषां लोकवत् सारतः परिमाणतो वा फलविशेषस्य। सर्वत्र फलोत्पत्तिरस्ति इति चेदपि परिमाणतः फलं विद्यते, लोकतः फलं विद्यते इति यत् सूत्रम् उक्तं तद्रीत्या वेदनस्य फलमस्ति, किन्तु अनुष्ठानजन्यफलापेक्षया तत्तु फलं न्यूनमेव भवति, न त्वधिकम् उच्यते। अतः वेदनमात्रेण फलप्राप्तौ अनुष्ठानवैयस्यम् इति न भवति। अनुष्ठानात् यत् फलं जायते तद् वेदनापेक्षयापि अधिकं भवति। एतच्च अस्माभिः तरति ब्रह्महत्यां योऽश्वमेधेन यजते यौचैनमेवं वेद इत्युदाहरणेन व्याख्यातं। नाम एतच्च सूत्रं तरति ब्रह्महत्याम् इत्यत्र व्याख्यातम्। छन्दोगाश्च केवलात् अनुष्ठानात् विद्यासहिते अनुष्ठाने फलातिशयम् आमनन्ति। न केवलं महर्षिणा एवमुक्तं, किन्तु छन्दोगश्रुतिरपि तत्र अनुकूला अस्ति। केवलात् अनुष्ठानात् नाम अनुष्ठानम् उत्तरीत्या अनुष्ठानस्य फलाधिक्यम् अस्ति चेत् तर्हि अनुष्ठानमेव फलजनकम्। ज्ञानस्य फलं कुतो उच्यते इति चेत् केवलाद् अनुष्ठानात् अर्थज्ञानेन यदनुष्ठानं तस्य फलाधिक्यमस्ति इति छन्दोगाः आमनन्ति। विद्याधीते अनुष्ठाने फलातिशयम् आमनन्ति। तेन उभौ कुरुते यश्चैतदेवं वेद यश्च न वेद। तेन उभौ कुरुतः। यश्च एतद् एवं वेद यश्च न वेद, यश्च ज्ञानवान् सोऽपि करोति, यश्च न वेद सोऽपि करोत्येव। तर्हि फलाधिक्यं कथं भवति? यदि उभयोः अनुष्ठानजन्यं फलम् उभयोः यदि तुल्यं चेत् तर्हि ज्ञानवतः अज्ञानिनश्च भेदो न स्यात्, ज्ञानवतः श्रमः विफलः स्यात् चेत् नाना तु विद्या च अविद्या च। नाना अन्यः इत्यर्थः, विद्या च अविद्या च अन्या भवति। अतः विद्याजन्यं फलम् अन्यादृशम्, अविद्याजन्यं फलम् अन्यादृशं भवति। अतः फले विशेषः भवति। ज्ञानवतः अनुष्ठानेन यत् फलं तादृशं फलम् अज्ञानिनः अनुष्ठानेन न लभ्यते, तदपेक्षया न्यूनमेव फलम् आप्यते तेन। यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति। विद्या नाम ज्ञानं यदेव विद्यया करोति, ज्ञात्वा करोति, श्रद्धया उपनिषदा च तदेव वीर्यवत्तरं भवति इत्यनेन ज्ञानपूर्वकम् अनुष्ठानेन फलाधिक्यं जायते, वीर्यवत्तरता भवति। अनुष्ठानस्य वीर्यवत् फलजनकत्वेपि ज्ञानेन यदनुष्ठानं तद् वीर्यवत्तरं भवति। यद्यपि अंगावबद्धोपात्तिः अत्र उपास्तिः अत्र विद्याशब्देन विवक्षिता, तथापि न्यायः सर्वासु विद्यासु समानः। अत्र विद्याशब्देन अंगावबद्ध उपासना उच्यते। अतः विद्याशब्देन ज्ञानं साक्षात् नोच्यते, अंगादिभिः अंगैः सहितस्य अनुष्ठानम् उच्यते। तथापि विद्यायाः यत् फलं तद् अविद्यया न जायते इति अयं न्यायः तत्तु सर्वत्र समानः। तथापि न्यायः सर्वास्वपि विद्यासु समानः। अत्र विद्यया करोति इत्यस्य अंगावबद्ध उपासनम् उच्यते, किन्तु यद् विद्यया करोति तदेव वीर्यवत्तरं भवति इति यः न्यायः सः सर्वत्रापि समानः एव भवति। अतः अनुष्ठानं फलं चेदपि नात्यन्तं ज्ञानम् उपेक्षितमिति
ज्ञानस्य अवश्यम् अपेक्षा अस्ति, यतोहि तस्य फलातिशयजनकत्वम् अस्ति इति हेतोः ज्ञात्वा यदनुष्ठानं तद् उत्कृष्टतरं भवति इत्युक्तम्। तत्र पूर्वपक्षी पृच्छति, कुतस्तव एतावती वेदने भक्तिः? यतः कश्चित् अनुष्ठानं यद्यनुष्ठानं नानुतिष्ठति, यदोक्तं कर्म नाचरति चेत् तद्विषये निन्दा भवति, यस्तु अनुतिष्ठति तद्विषये स्तुतिः। किन्तु तथापि वेदनायाः स्तुत्यर्थं वेदनायाः माहात्म्यम् एतावत् वर्ण्यते, किमत्र तात्पर्यम्? कुतस्तव एतावती वेदने भक्तिः इति चेत् प्रतिद्वन्द्विना सैव पृच्छति, कुतस्तव एतावान् प्रद्वेषः? वेदनायाः स्तुतिः ज्ञानस्य स्तुतिर्न कार्या इति कुतः द्वेषः अस्ति? यदि अहं तं पक्षं साधयामि इत्यतः भक्तिरस्ति इति चेत् तर्हि त्वं नाङ्गीकरोषि इति हेतोः तत्र द्वेषः अस्ति वा तव? पृच्छति। कुतस्तव एतावती वेदने भक्तिः इति चेत् कुतो वा तव एतावान् प्रद्वेषः? प्रशंसा तु अस्माभिः भूयसी दर्शिता। नाम किमस्ति? प्रशंसा अस्ति इति हेतोः अस्माभिः भक्तिः प्रतिपाद्यते। न कर्तव्यमिति भवता निन्दा इति यदि प्रदर्श्यते चेत् तदनुरोधेन चिन्तयामः। प्रशंसा विषयक अर्थज्ञान विषयक प्रशंसा बोधकानि वाक्यानि बहूनि सन्ति। अस्माभिः दर्शिता च, अस्माभिः भूयसी दर्शिता। निन्दान्तो न क्वाप्युपलभामहे। ज्ञानेन करणे दोषो भवति इति निन्दां प्रतिपादयतु, तर्हि तदनन्तरं ज्ञानस्य प्रशंसा न कर्तव्या इति किञ्चित् चिन्तयामः। किन्तु न क्वचित् उपलभामहे, न क्वापि उपलभामहे। अर्थज्ञानस्य वेदनायाः निन्दा इति नैव अस्ति। अतो हेतोः प्रशंसा अस्ति चेत् तर्हि प्रशंसनीयस्य प्रशंसा युज्यते एव। किञ्च एतावन्मात्रं नास्ति, इतोपि प्रशंसा अस्ति। किन्तु कर्मजन्यम् अपूर्वं यथा मरणाद् ऊर्ध्वं जीवेन सह गच्छति, तथा विद्याजन्यमप्यपूर्वं गच्छति। अत्यन्तं श्लाघनीयः विषयः। विद्या सर्वत्र उपकारिणी, विद्ययापि किञ्चित् अपूर्वं जायते, तदपि सः गच्छति। कर्मजन्यमपूर्वं यथा मरणादूर्ध्वं जीवेन सह गच्छति, तथा विद्याजन्यमप्यपूर्वं गच्छति। तथा च वाजसनेयिनः आमनन्ति तं विद्याकर्मणि समन्वारभेदे पूर्वप्रज्ञा च। पूर्वं येन तस्य ज्ञानमासीत् तादृशं ज्ञानं च तस्मिन् भवति, तस्य भवति। विद्याकर्मणि समन्वारभेदे तेन सहैव गच्छतः, पूर्वप्रज्ञा च तेन सह आगच्छति। अत एव बह्वी तु स्थितिः दर्शितैव। पण्डितानां पापक्षयः विद्याभ्यासेन विद्यायां श्रमकरणेनैव भविष्यति। विद्यातीर्थे जगति विबुधाः पातकं क्षालयन्ति इति कश्चन श्लोकविशेषः। तत्र योगिनः ध्यानतीर्थे लज्जातीर्थे स्त्रियः पापं क्षालयन्ति, तत्र विबुधाः पण्डिताः, पण्डितानां पापक्षयः कथं भवति इति चेत् विद्यातीर्थे जगति विबुधाः। विद्यायां परिश्रमेण तेषां पापक्षयः भवति, अतः ज्ञानं जायते, तादृशं ज्ञानं तज्जन्यमपूर्वं च सः गच्छति। तस्मात् अध्ययनवत् अर्थज्ञानस्यापि विहितत्वात् अर्थज्ञानाय वेदो व्याख्यातव्यः। यथा अध्ययनं विहितम् एवम् अर्थज्ञानमपि तस्मै विहितमेव अस्ति। तादृश अर्थज्ञानसिद्धये वेदः व्याख्यातव्यः।
अतः भाष्यस्य विषयलाभार्थम् एतावान् विचारः कृतः। अर्थज्ञानस्य अपेक्षा अस्ति न वा इत्यर्थम् अर्थज्ञानहेतुभूतस्य अध्ययन अधीयमानस्य वेदस्य प्रामाण्यं तत् दैविध्यं तस्य अर्थबोधकत्वम् इत्यादि विचार्य व्यवस्थाप्य अध्ययनं च सिद्धान्तयित्वा सम्प्रति तदनु अर्थज्ञानस्यापि अपेक्षितत्वम् अबादीति भाष्यकारः। तादृशम् अर्थज्ञानम् अत्र अस्माभिः अस्मिन् ग्रन्थे उच्यते, वेदार्थः प्रतिपाद्यते। अतः अनुबन्धचतुष्टय सम्पादनार्थम् एतावान् तत्र अनुबन्धचतुष्टयान्वितमभूतस्य विषयस्य बोधनार्थं तत्र विषयस्य बोधनं साक्षात् अयं विषयः इत्युक्त्वा विषयस्य सप्रमाणम् अयमेव विषयः अस्य च विषयता कथम् इति प्रतिपादनपूर्वकं भाष्यकारैः अर्थः प्रदर्शितः। विषयप्रयोजनसम्बन्ध अधिकारिज्ञानमन्तरेण श्रोतृप्रवृत्त्यभावात् विषयादयः निरूप्यन्ते। अनुबन्धचतुष्टयम् इत्युच्यते विषयः, सर्वस्यापि ग्रन्थस्य विषयः, फलं, सम्बन्धः, अधिकारी। यावती वा जिज्ञासा भवतु अस्माकम् अधिकारित्वं कस्मिन् ग्रन्थे अस्ति इति पर्यालोचनं। सर्वत्र सूत्रार्थः एव वर्ण्यते इति चेदपि व्याकरणं जिज्ञासमानेनापि साक्षात् महाभाष्ये नारम्मणि वयं न तावत् तीक्ष्णबुद्धयः। प्राचीने काले तु तथैव आसीत्, सूत्रपाठः तदनु महाभाष्यमेव आसीत्। अस्माभिः तथा न शक्यते सूत्राणां सामान्यतः अर्थः अवगन्तव्यः, तदनु विशिष्य विचारः कर्तव्यः। उद्देशः लक्षणं परीक्षा इति वत् उद्देशरूपेण कश्चित् ग्रन्थः पठनीयः। अतएव स्तरेण सुखबोधार्थं सिद्धान्तकौमुदी रचिता। तत्र अर्थविशेषजिज्ञासायां तादृशजिज्ञासा शान्ति स्वयमेव भट्टोजिदीक्षितविदुषा प्रौढमनोरमा इति ग्रन्थः रचितः। इत्येवं स्तरेण गन्तव्यम्। एवं रीत्या अधिकारी कः, अत्र अधिकारी इति ज्ञातव्यः। कः विषयः प्रतिपाद्यते, यतो हि विषयस्य अस्मदवीप्सितत्वे अस्माभिः ज्ञेयत्वे तत्र प्रवृत्तिर्भवति। एवं प्रयोजनज्ञानम् अपेक्षते। अस्य ग्रन्थस्य पठनेन मम किं प्रयोजनं भवति, तादृश अनुबन्धचतुष्टय प्रतिपादनार्थं तत् ते अन्तरेण अनुबन्धचतुष्टय ज्ञानम् अन्तरेण श्रोतृप्रवृत्तिर्न भवति इति हेतोः चतुष्टयं प्रतिपाद्यते। व्याख्यानस्य व्याख्येयो वेदः विषयः। यद्भाष्यं नाम वेदार्थव्याख्यानं। व्याख्यानस्य या व्याख्येयो वेदः सः वेदः विषयः। तदर्थज्ञानं वेदार्थज्ञानं प्रयोजनं। व्याख्यानव्याख्यैववः सम्बन्धः ग्रन्थकर्तुः ग्रन्थेन सह। ज्ञानार्थी च अधिकारी, यश्च जिज्ञासते वेदार्थं जिज्ञासते सः अधिकारी भवति। यद्यपि एतावत् प्रसिद्धं तथापि वेदस्य विषयाद्यभावे व्याख्यानस्यापि परमविषयादिकं न स्यात्। अनुबन्धचतुष्टयं ग्रन्थस्य उक्तं, किन्तु अयं ग्रन्थः कीदृशग्रन्थः, वेदभाष्यरूपः ग्रन्थः, किन्तु वेदोपि अन्ततः ग्रन्थः एव अस्ति। वेदाख्यग्रन्थस्य अनुबन्धचतुष्टयं
किम् इति नोच्यते चेत् अस्य व्याख्यानग्रन्थस्य विषयः वेदस्य तथा व्याख्यायमानस्य वेदस्य विषयज्ञान अभावे परमविषयज्ञानं न स्यात्। परमो यः वेदः प्रधानतया व्याख्येयः तस्य विषयः कः इति ज्ञानमपि अवश्यम् अपेक्षते इति हेतोः वेदाख्यग्रन्थस्य अनुबन्धदृष्टिम् उच्यते। वेदस्य विषयाद्यभावे व्याख्यानस्यापि परमविषयादिकं न स्यात्। व्याख्यानस्य वेदभाष्याख्यस्य परमविषयज्ञानं न स्यात् इति हेतोः वेदस्य अनुबन्धदृष्टिम् उच्यते। वेदे पूर्वोत्तरकाण्डयोः क्रमेण धर्मब्रह्मणी विषयः। पूर्वकाण्डे धर्मो विषयः, उत्तरकाण्डे ब्रह्म विषयः। अतः क्रमेण पूर्वोत्तरकाण्डयोः धर्मब्रह्मणी विषयः। कुतः तयोर्विषयत्वम् उच्यते? तयोरनन्यलभ्यत्वात्। धर्मो वा ब्रह्म वा अन्येन प्रमाणेन न लभ्यते इति हेतोः अनन्यलभ्य शब्दार्थः तत्रापि प्रत्यक्षेण अनुविद्या वा यस्तूपायो न विद्यते इति अन्येन उपायेन अलभ्यत्वम् अलभ्यः अर्थः अत्र प्रतिपाद्यते इत्येव वेदलक्षणम् उक्तम्। अतः धर्मब्रह्मणोः अन्येन उपायेन लाभो नास्ति इति हेतोः अनन्यलभ्यत्वं युज्यते। कथं तयोः अनन्यलभ्यत्वं चेत् तथा च पुरुषार्थानुशासने सूत्रितं धर्मब्रह्मणि वेदैकवेद्ये। वेदैकवेद्ये एकेन वेदेनैव वेद्यम् अन्यः उपायः नास्ति इत्यतः धर्मस्य ब्रह्मणस्य वेदैकवेद्यता अस्ति। एवं जैमिनीय द्वितीयसूत्रे चोदनैव धर्मे प्रमाणम्। चोदना प्रमाणमेव इति नियमद्वयं सम्प्रदायविद्धिरभीतम्। चोदनैव धर्मे प्रमाणम् इत्यत्र एवकारस्य उभयत्र अन्वयम् अङ्गीकृत्य चोदनैव प्रमाणं चोदनातिरिक्तं प्रमाणं नास्ति एव। चोदनातिरिक्तस्य प्रमाणस्य अभावेपि चोदनायाः प्रामाण्यमस्ति वा चेत् अवश्यं चोदना प्रमाणमेव इति चोदनायाः कर्मचोदना ब्राह्मणानि इत्या वेदस्य ब्राह्मणाख्यस्य प्रामाण्यम् उक्तम्। तदेव प्रमाणं, तदतिरिक्तं प्रमाणं नास्त्येव, तच्च प्रमाणमेव। चोदनैव धर्मे प्रमाणं चोदना प्रमाणमेव इति नियमद्वयं सम्प्रदायविद्भिः अभिहितम्। चोदनैव इत्यमुमर्थम् उपपादयितुं चतुर्थसूत्रे प्रत्यक्षविषयत्वं धर्मस्य निराकृतम्। चोदनैव धर्मे प्रमाणं चेत् चोदनातिरिक्तप्रमाण अभावः प्रमाणेन अगम्यत्वं वेदस्य प्रतिपादने प्रत्यक्षसिद्धत्वं न भवति वा इति चेत् प्रत्यक्षसिद्धत्वतिरस्कारोऽपि कृतः, निराकरणमपि कृतः। चोदनैव इति अमुमर्थम् उपपादयितुं चतुर्थसूत्रे प्रत्यक्षविषयत्वं धर्मस्य निराकृतम्। प्रत्यक्षम् अनिमित्तं विद्यमान उपलम्भनत्वात्। विद्यमानः यः अर्थः तादृशस्य उपलब्धौ प्रत्यक्षं निमित्तं भवितुमर्हति इति चेदपि अत्र धर्माख्यं यत् फलं, धर्मेण कर्मणा यत् फलं जायते तत् फलं विद्यमानतया इन्द्रियादिभिः नावगम्यते। किञ्च यत् सम्प्रति अस्ति तादृशमेव फलं प्रत्यक्षेण अवगन्तुं शक्यते। तस्यैव ज्ञानं प्रत्यक्षेण भवितुमर्हति। यः अर्थः भावी तस्य ज्ञानं न भवितुमर्हति। धर्मस्य च यागरूपस्य फलं भावी स्वर्गादिरूपम् इति हेतोः अनुष्ठानाद् ऊर्ध्वम् उत्पत्स्यमानस्य धर्मस्य पूर्वम् अविद्यमानत्वात्
अनुष्ठानात् पूर्वम् अविद्यमानत्वात् न प्रत्यक्ष योग्यता अस्ति। विद्यमानस्यैव प्रत्यक्षं भवितुमर्हति, अविद्यमानस्य विद्यमानोपलम्भनत्वात् प्रत्यक्षस्य प्रत्यक्षम् अनिमित्तम्। अस्तु सम्प्रति नोपलभ्यते, किन्तु उत्तरकाले यदा उपलभ्यते तदानीं प्रत्यक्षं प्रमाणं भवितुमर्हति खलु इति चेत् उत्तरकालेऽपि रूपादिराहित्यात् न इन्द्रियैरवगम्यते। बहिरिन्द्रियजन्यं प्रत्यक्षं प्रति रूपं कारणं, रूपद्रव्यस्य कारणत्वात् अस्मिंश्च दृष्टे रूपादिराहित्यात् आदिवदेन किं स्पर्शः इत्यादिकं ग्राह्यम्, तत्तत् प्रत्यक्षनिमित्तभूतम्। अतः उत्तरकालेऽपि रूपादिराहित्यात् न इन्द्रियैः अवगम्यते। अत एव द्रष्टुम् अशक्यं, प्रत्यक्षीकर्तुम् अशक्यम् इत्यतः एव तत्फलम् अदृष्टमित्युच्यते। अत एव अदृष्टमिति सर्वैः अभिधीयते। अस्तु, प्रत्यक्षम् इति प्रमाणं मा भूर्नाम अनुमितिः अनुमानं तु स्यादेव खलु चेत् लिङ्गादिराहित्यात् न अनुमानविषयत्वमप्यस्ति। धर्मे वा ब्रह्मणि वा लिङ्गं नास्ति, इत्यतः लिङ्गादिराहित्यात् तद्बोधक हेतोरभावात् न अनुमानं भवितुमर्हति, न अनुमानविषयत्वमप्यस्ति। कथं सुखदुःखाभ्यां धर्मज्ञानं भवितुमर्हति खलु। यथा वेदविहितकर्मणः अनुष्ठानेन धर्मरूपेण सुखोत्पत्तिः भवति, विरुद्धाचरणेन दुःखोत्पत्तिः भवति, तर्हि सुखदुःखयोः लिङ्गत्वं भवितुमर्हति खलु इति चेत् भो तत्र अविहितकर्माचरणं प्रत्यक्षतः दुःखोत्पत्तिः भवति इति ज्ञायते। अनयोः कार्यकारणभावः केन उक्तः? वेदेनैव उक्तः। लिङ्गलिङ्गिभावः वेदेनैव गम्यते। अविहितकर्माचरणात् दुःखं भवति इति अनुभूयमानस्य दुःखस्य हेतुः कः इति कार्यकारणभावः न लोकतः। उक्तरीत्या कालान्तरभावी दुःखमिति हेतोः तदस्माभिः निश्चेतुम् अशक्यम्। तत्र अनयोः नाम दुःखजनकत्वम् अधर्मस्य इति कथं ज्ञायते? वेदेनैव ज्ञायते इति हेतोः। लिङ्गाश्रयणार्थमपि वेदापेक्षा अस्ति। लिङ्गलिङ्गिभावः वेदेनैव गम्यते। अतः लिङ्गादिसद्भावोऽपि नास्ति, ततश्चोदनैव धर्मे प्रमाणम्। अतः धर्मे धर्माख्यस्य विषयस्य ज्ञानं वेदेनैव भवति अनन्यलभ्यत्वम् इत्येतत् प्रतिपादितम्। एवं ब्रह्माख्यस्य विषयस्य ज्ञानमपि वेदेनैव भवति इत्यर्थम् आरभते। वैयासिकस्य तृतीयसूत्रस्य द्वितीयवर्णके ब्रह्मणः सिद्धवस्तुनोऽपि शास्त्रैकविषयत्वं भाष्यकृद्भिः व्याख्यातम्। सिद्धवस्तुनोऽपि ब्रह्मणः, यतः धर्मवत् इदानीं नोत्पद्यते इति नास्ति, इदानीं नास्ति कालान्तरेण उत्पत्स्यते इति। अत्र तु ब्रह्म सिद्धवस्तु, तथापि तस्य ज्ञानं शास्त्रैकविषयत्वं, शास्त्रेणैव भवति तज्ज्ञानम् इति भाष्यकृद्भिर्व्याख्यातम्। शास्त्रादेव प्रमाणात् जगतः जन्मादिकारणं ब्रह्माधिगम्यते इत्यभिप्रायः, ब्रह्म अधिगम्यते इत्यभिप्रायः। शास्त्रादेव प्रमाणात् अतिरिक्तं प्रमाणं नास्ति। किं ज्ञायते? जगतः जन्मादिकारणं ब्रह्म, अस्य जगतः जन्मादिकारणभूतं यद् ब्रह्म, तादृशं ब्रह्म अधिगम्यते, ज्ञायते। केन? शास्त्रप्रमाणादेव, शास्त्रादेव प्रमाणात् इत्यतः अतिरिक्तं प्रमाणं नास्ति। श्रुतिश्च भवति
नावेदविन्मनुते तं बृहन्तम् अवेदवित् यस्तु वेदं न जानाति वेदार्थं न अवगच्छति सः तं बृहन्तं न मनुते ब्रह्मज्ञान नाम वेदे वेदैकवेद्यं ब्रह्म यस्तु अवेदवित् तेन ब्रह्मपदार्थः ज्ञातुम् अशक्यः नावेदविन्मनुते तं बृहन्तम् तत्र उपपत्तिः पूर्वाचार्यैः एवम् उदीरिता रूपलिंगादिराहित्यात् न मांतर योग्यता मा ज्ञानम रूपलिंगादिराहित्यात् अन्यत् अन्यामा मांतरम मांतरस्य ज्ञानांतरस्य योग्यता नास्ति प्रमाणांतरस्य योग्यता नास्ति तस्मात् अनन्यलभ्यत्वात् अस्ति धर्मब्रह्मणोः वेदविषयत्वम् धर्मब्रह्मणोः अनन्यलभ्यत्वात् वेदविषयत्वम् अस्ति एव तदुभयज्ञानं वेदस्य साक्षात् प्रयोजनम् वेदस्य साक्षात् प्रयोजनं भवति धर्मब्रह्मणोः ज्ञानं नाम इदानीम् अस्माभिः वेदस्य अनुबन्धदृष्टेन उच्यते भाष्यस्य अनुबन्धदृष्टेन तु दृष्टं वेदस्य विषयः नाम पूर्वकाण्डे धर्मः उत्तरकाण्डे ब्रह्म उभयोः ज्ञानं प्रयोजनं तद्वयस्य ज्ञानं वेदस्य साक्षात् प्रयोजनम् न च तस्य ज्ञानस्य सप्तद्वीपावसुमती राजासु गच्छति इति ज्ञानवत् अपरुषार्थपर्यवसायित्वं शङ्कनीयम् ओ ब्रह्मपदार्थज्ञानेन पुरुषार्थः कश्चित् जायते वा तत्र उत्तरीत्या ब्रह्मपदार्थज्ञानेनापि पुरुषार्थः भवितुमर्हति किन्तु धर्मज्ञानेन किं भविष्यति चेत् धर्मप्रयुक्तस्य पुरुषार्थस्य स्तूयमानत्वात् धर्मप्रयुक्तः पुरुषार्थः अस्ति एव तद्विषयिणी स्तुतिरपि अस्ति का स्तुतिः धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठं प्रजा उपसर्पन्ति धर्मेण पापमपनुदति धर्मे धर्मे सर्वं प्रतिष्ठितं तस्मात् धर्मं परमं वदन्ति धर्मः विश्वस्य जगतः प्रतिष्ठारूपः अस्ति लोके धर्मिष्ठं प्रजाः उपसर्पन्ति तत्समीपे गच्छन्ति स च धर्मवित् धर्मेण पापम् अवनुदति पापानि क्षालयति अतः पापावनोदकत्वात् प्रतिष्ठाभूतः धर्मः इति हेतोः धर्मस्यापि पुरुषार्थत्वमस्ति यदि धर्मः एव पुरुषार्थश्च तर्हि ब्रह्मज्ञानं किं करोति चेत् धर्मः एव पुरुषार्थः इति न किन्तु धर्मस्यापि पुरुषार्थत्वमस्ति कथं यथा उद्दण्डस्य राज्ञः नियामकत्वात् उत्कृष्टः दण्डः यस्य सः उद्दण्डः उद्दण्डस्य राज्ञः नियामकत्वात् विविधमानयोः पुरुषयोर्मध्ये दुर्बलस्यापि राजसाहाय्यात् जयहेतुत्वाच्च धर्मः पुरुषार्थः द्वयोर्विविधमानयोः पुरुषयोर्मध्ये राजा उद्दण्डश्चेदपि राजसाहाय्यं यस्य अस्ति सः दुर्बलश्चेदपि जयति विविधमानयोः पुरुषयोर्मध्ये दुर्बलस्यापि राजसाहाय्यात् जयहेतुत्वं यथा अस्ति एवं धर्मः दुर्बलः ब्रह्मज्ञानापेक्षयापि किन्तु श्रुतिसाहाय्यं तस्य अस्ति इति हेतोः सोऽपि पुरुषार्थतां प्राप्नोति धर्मविषये स्तुतिः धर्मज्ञानस्य स्तुतिरस्ति इति हेतोः सोऽपि पुरुषार्थतां प्राप्नोति तथा च वाजसेयिनः सृष्टिप्रकरणे समामनन्ति तच्छ्रेयोरूपमत्यसृजत धर्मं तदेतत् क्षत्रस्य क्षत्रं यद्धर्मस्तस्मात् धर्मात् परं नास्ति
अबलीयान् बलीयांसम् आशंसन्ते धर्मेण यथा राज्ञा एवम्। तत् ब्रह्म श्रेयरूपम् अत्यसृजत धर्ममिति तदेतत् क्षत्रस्य क्षत्रम्। क्षत्रस्य राज्ञः अपि क्षत्रं किं धर्मः एव अस्ति। तस्मात् धर्मात् परं नास्ति। धर्मात् परं किञ्चित् नास्ति। अथो अबलीयान् बलीयांसम् आशंसते धर्मेण यथा राज्ञा। यथा राज्ञा उच्यते चेत् अबलीयानपि पुरुषः बलीयांसम् आशंसते जनाः आशंसन्ते। एवम् अत्र धर्मः श्रुत्या स्तूयमानः इति हेतोः वस्तुतः अबलीयानपि बलीयान् भवति। एवं रीत्या धर्मस्य पुरुषार्थतया स्तूयमानत्वात् पुरुषार्थता अस्ति। एवं ब्रह्मज्ञानस्य तु पुरुषार्थता अस्ति इति नैव वक्तव्यं, तथापि प्रमाणानि प्रदर्श्यन्ते। ब्रह्मविदाप्नोति परं ब्रह्मवेद ब्रह्मैव भवति। तरति शोकम् आत्मवित् इत्यादि श्रुतिषु ब्रह्मज्ञानप्रयुक्तः पुरुषार्थः सिद्धः। इत्यादिषु ब्रह्मज्ञानप्रयुक्तः पुरुषार्थः प्रसिद्धः। तदुभयज्ञानार्थी वेदे अधिकारी। यश्च धर्मज्ञानमपि वाञ्छति प्रार्थयति, ब्रह्मज्ञानमपि अर्थयते, उभयज्ञानार्थी अत्र अधिकारी भवति। स च अधिकारी कः? स च त्रैवर्णिकः पुरुषः। ब्राह्मण क्षत्रिय वैश्याख्य त्रैवर्णिकः यः पुरुषः सः अत्र अधिकारी भवति। स्त्रीशूद्रयोस्तु सत्यामपि ज्ञानापेक्षायाम् उपनयन अभावेन अध्ययन राहित्याद् वेदे अधिकारः प्रतिबद्धः प्रतिषिद्धः इति पाठान्तरम्। स्त्रीशूद्रयोः तर्हि ज्ञानापेक्षा नास्ति वा? अद्य ज्ञानापेक्षा अस्ति एव। परं ब्रह्म तैरपि ज्ञेयमेव अस्ति। स्त्रीभिः एवम् अन्त्यवर्णैश्च सत्यामपि ज्ञानापेक्षायाम् उपनयन संस्कारः तेषाम्। उपनयन अभावेन अध्ययन राहित्यात् अध्ययनार्थम् उपनयनम् अवश्यं कर्तव्यम्। ब्राह्मणेनापि अनुपनीतेन अध्ययनं न कर्तुं शक्यम्। अतः उपनयन संस्कारः अवश्यम् अपेक्षितः। स च अध्ययनार्थः संस्कारः। अतः तादृश उपनयन संस्कार अभावेन तयोः अध्ययने वेदे अधिकारः प्रतिबद्धः। तर्हि तेषां धर्मज्ञानं ब्रह्मज्ञानं च कथं जायेत इति चेत् धर्मब्रह्मज्ञानं तु पुराणादिमुखेन उत्पद्यते। त्रयीण श्रुतिगोचरा तेषामिति हेतोः एव पुराणं रचितम् उच्यते। धर्मब्रह्मज्ञानं तु पुराणादिमुखेन उत्पद्यते। तस्मात् त्रैवर्णिकपुरुषाणां वेदमुखेन अर्थज्ञाने अधिकारः। तेषां वेदप्राप्तिरस्ति इति हेतोः वेदमुखेन अर्थज्ञाने तेषाम् अधिकारः। अधिकारी त्रैवर्णिकः पुरुषः, विषयः धर्मः ब्रह्म च, तज्ज्ञानं फलं वेदस्य। सम्बन्धस्तु वेदस्य धर्मब्रह्मभ्यां सह प्रतिपाद्य प्रतिपादकभावः।
तदीय ज्ञानेन सह जन्यजनक भावः वेदार्थ ज्ञानेन सह वेदस्य जन्यजनक भावः प्रतिपाद्येन विषयेन सह प्रतिपाद्य प्रतिपादक भावः भवति त्रैवर्णिक पुरुषैः सह उपकार्योपकारक भावः सम्बन्धः वेदस्य तदेवं विषयादि अनुबंध चतुष्टयम् अवगत्य समाहित धियः श्रोतारः वेद वेद व्याख्याने प्रवर्तन्ताम् ईदृशं फलम् अस्माभिराप्तव्यमिति हेतोः पठ्यते इति प्रयोजनं विषयः सम्बन्धः अधिकारी इत्यादि चतुष्टयम् अवगत्य समाहित धियः चाञ्चल्यं विना उक्तार्थस्य प्रामाण्यम् अस्ति न वा इति विचारम् कृत्वा तत्सर्वम् अस्माभिः विचारितमिति हेतोः समाहित धियः वेदव्याख्याने प्रवर्तन्ताम् अनुबंध चतुष्टयानन्तरम् एवं महता प्रयासेन वेदस्य प्रामाण्यं व्याख्येयता अध्ययनस्य विहितत्वं ज्ञानस्यापि विधायकवाक्यानि अर्थज्ञानविषये प्रशंसा इत्यादिकं सर्वं दृष्टं तथापि अङ्गानाम् अपेक्षा अस्ति न वा इति विषयः न वर्णितः अतः शिक्षादीनि यानि षडङ्गानि तेषाम् अपेक्षा तत्फलं च किमिति प्रतिपादयितुम् आरभते अतिगम्भीरस्य वेदस्य अर्थम् अवबोधयितुं शिक्षादीनि षडङ्गानि प्रवृत्तानि अतिगम्भीरः वेदार्थः तादृश अर्थबोधनाय शिक्षादीनि षडङ्गानि प्रवृत्तानि अत एव तेषाम् अपरविद्यारूपत्वं मुण्डकोपनिषदि आथर्वणिकाः आमनन्ति शिक्षादीनां षण्णाम् अङ्गानां वेदवत् प्राधान्यमस्ति यथा वेदादीनाम् अपरविद्यात्वम् एवं शिक्षादीनाम् अङ्गानामपि अपरविद्यात्वमस्ति इति मुण्डकोपनिषदि आथर्वणिकाः अथर्ववेदाध्येतारः आमनन्ति द्वे विद्ये वेदितव्ये इति स्म यद् ब्रह्मविदो वदन्ति परा चैव अपरा च द्वे विद्ये वेदितव्ये ज्ञातव्ये इति स्म यत् ब्रह्मविदो वदन्ति ब्रह्मज्ञानिनः वदन्ति ते के परा चैव अपरा च तत्र अपरा नामक तत्र अपरा ऋग्वेदो यजुर्वेदः सामवेदो अथर्ववेदः शिक्षा कल्पो व्याकरणं विलुप्तं छन्दो ज्योतिषमिति ऋग्वेदादयः वेदाः शिक्षादीनि अङ्गानि च अपरात्वं प्राप्नुवन्ति अपरा विद्या इत्यनेन एताः विद्याः उच्यन्ते तर्हि का परा चेत् अथ परा यया तत् अक्षरमधिगम्यते अक्षरं नाशरहितं क्षयरहितं ब्रह्म यया अधिगम्यते सा विद्या परा इति साधनभूत धर्मज्ञान हेतुत्वात् षडङ्गसहितानां कर्मकाण्डानाम् अपरविद्यात्वं न केवलं ऋग्वेदादि वेदचतुष्टयस्यैव इति किन्तु षडङ्गस्यापि अपरविद्यात्वम् अस्ति षडङ्गसहितानां कर्मकाण्डानाम् अपरविद्यात्वं परमपुरुषार्थभूत ब्रह्मज्ञान हेतुत्वात् उपनिषदां परविद्यात्वम् धर्मोऽपि पुरुषार्थः अस्त्येव इत्युक्तं किन्तु परमः पुरुषार्थः मोक्षः तादृशपुरुषार्थ भूतं यद् ब्रह्मज्ञानं तादृशस्य ब्रह्मज्ञानस्य हेतुत्वात् उपनिषदां परविद्यात्वम् तत्र वर्णस्वरादि उच्चारणप्रकारः यत्र उपदिश्यते सा शिक्षा नामका यत्र वर्णस्वराद्युपदेशः भवति तथा च तैत्तिरीयाः उपनिषदारम्भे समापनन्ति शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः
इत्युक्तशीक्षाध्यायः। वर्णः अकारादिः स्वरः स च अङ्गभूतशिक्षाग्रन्थे स्पष्टमुदीरितः। त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः। अतः अकारादयः स्वराः वर्णाः यत्र उपदिश्यन्ते एवं स्वरः उदात्तादिः उदात्तः अनुदात्तः स्वरितः इत्यादि स्वरः यत्र उपदिश्यते सोऽपि तत्रोक्तः शिक्षायामुक्तः उदात्तश्चानुदात्तश्च स्वरितश्च स्वरास्त्रयः। मात्रा ह्रस्वादिः सापि तत्रोक्ता ह्रस्वदीर्घः कृत इति कालतो नियमा अचि। वर्णः स्वरः मात्रा बलम्। बलं नाम किं? स्थानप्रयत्नौ बलशब्देन उच्यते। तत्र अष्टौ स्थानानि वर्णानाम् इत्यादिना स्थानमुक्तम्। अचोस्पृष्टा येन स्त्रीषन् नेमे इत्यादिना प्रयत्नः उक्तः। सामसन्तानः साम नाम किं? सामशब्देन साम्यत्वम् उक्तम्। अतिद्रुत अतिविलम्बित इत्यादि दोषराहित्येन माधुर्यादि गुणहेतु गुणयुक्तत्वेन उच्चारणं साम्यम्। अतिद्रुतत्वमपि न स्यात् अतिविस्तृतत्वम् अतिविलम्बितत्वमपि न स्यात्। ज्ञानमपि न कर्तव्यम्। ज्ञानार्थम् अन्यः वेदः अस्ति इत्यतः मन्त्रः न गेयः इति। अतिविलम्बित गीत्यादि दोषराहित्येन माधुर्यादि गुणयुक्तत्वेन उच्चारणं साम्यम्। तदेव साम इत्युच्यते। शिक्षायामपि गीति शीघ्री शिरःकम्पी इत्यादिना उपांशुदष्टं स्वरितम् इत्यादिना च दोषाः उक्ताः। अतः साम नाम माधुर्यतया उच्चारणम्। सन्तानः नाम संहिता। वायवायाहि इत्यत्र अवादेशः। इन्द्राग्नि आगतम् इत्यत्र प्रकृतिभावः इत्यादिषु आदेशः सन्तानरूपः। इन्द्राग्नि आगतम् इत्यत्र प्रकृतिभावः एव सन्तानरूपः। तयोः व्याख्यानं शिक्षायां नास्ति किन्तु व्याकरणे अस्ति इति हेतोः शिक्षायां न उक्तम्। एतच्च व्याकरणे अभिहितत्वात् शिक्षायाम् उपेक्षितम्। अतः वर्णादिज्ञानार्थं मात्रादिज्ञानार्थं शिक्षा अवश्यं पठनीया। अन्यथा दोषो भवति। उच्चारणदोषेऽपि सः दोषः वक्तुः अहिताय भवति। शिक्ष्यमाण वर्णादि वैकल्ये बाधस्तत्र उदाहृतः। शिक्ष्यमाणानां वर्णादीनाम् अन्यथा उच्चारणे लोपे वा बाधः तत्र उदाहृतः। मन्त्रो हीनस्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्रशत्रुः स्वरतोपराधात्। यः मन्त्रः हीनः केन हीनः? स्वरतो हीनः उदात्तादि स्वरतो हीनः वर्णतो वा अकारादि वर्णेन हीनः मिथ्या प्रयुक्तः। हीनत्वेऽस्ति मिथ्या प्रयुक्तो भवति सः तमर्थं नाह। मन्त्रस्य यः अर्थः तमर्थं नाह तादृशः मन्त्रः किं करोति? स वाग्वज्रः यजमानं हिनस्ति। यजमानं न रक्षति। यजमानं हिनस्ति यथेन्द्रशत्रुः स्वरतोपराधात्। स्वरेण हेतुना अपराधेन इन्द्रशत्रुर्वर्धस्व इति मन्त्रः यथा। स वाग्वज्रः यजमानं हिनस्ति। इन्द्रशत्रुर्वर्धस्व इत्यस्मिन् मन्त्रे इन्द्रस्य शत्रुः शमनकर्ता घातकः। इन्द्रस्य शमनं येन भवति सः इन्द्रशत्रुः वर्धस्व
इत्यस्मिन् अर्थे विवक्षिते तत्पुरुषसमासे समासस्य इति सूत्रेण तत्पुरुषत्वात् अन्तोदात्तेन भवितव्यम्। शत्रुर्वर्धस्व इति आद्युदात्तस्तु प्रयुक्तः। इन्द्रशत्रुर्वर्धस्व इति आद्युदात्तः प्रयुक्तः। आद्युदात्तः कमर्थं बोधयति इति चेत् तथा सति पूर्वपदप्रकृतिस्वरत्वेन बहुव्रीहित्वात् इन्द्रः शत्रुः यस्य सः इन्द्रशत्रुः इति बहुव्रीहुः प्रकृत्या पूर्वोक्तेन प्रकृतिस्वरेण इन्द्रशत्रुर्वर्धस्व इति आद्युदात्तः इन्द्रशब्दः यस्य जायमानस्य इन्द्रः शत्रुः घातकः भवति तादृशो वर्धस्व इति अर्थः लब्धः। आद्युदात्तस्तु प्रयुक्तः तथा सति पूर्वपदप्रकृतिस्वरत्वेन बहुव्रीहित्वात् इन्द्रः घातकः यस्य इत्यर्थः सम्पन्नः। तेन च यागेन पुत्रः उत्पन्नः इन्द्रः आगतः तं हत्वा इन्द्रः गतः तर्हि साफल्यं कथं जातं भवता तदेव प्रार्थितम्। इन्द्रः शत्रुः यस्य सः इन्द्रशत्रुः पृष्टः उत्पन्नः इन्द्रः आगतः सन्ति। तस्मात् स्वराज्यपराधपरिहाराय शिक्षाग्रन्थः अपेक्षितः। अनुदात्तादि स्वरगत अपराधपरिहाराय उच्चारणज्ञानाय शिक्षाग्रन्थः अपेक्षितः। यद्यपि पाणिनीया शिक्षा प्रधानभूता अस्ति किन्तु या कापि शिक्षा अध्येतव्या किञ्च अन्यासामपि शिक्षाणां वेदाङ्गत्वम् अस्त्येव। प्रसिद्धत्वात् पाणिनीयशिक्षायाः आश्रयणम्। अतः तस्य वेदस्य प्रातिष्ठिकरूपेण अन्याः याः शिक्षाः सन्ति ताः अपि वेदाङ्गतां प्राप्नुवन्त्येव। तदध्ययनापि वेदाध्ययनस्य अङ्गाध्ययनसिद्धिः भवति। अतः शिक्षायाः फलं स्वरवर्णादि दोषराहित्येन स्थानादिज्ञानेन तेषु स्थानेषु वर्णोच्चारणेन वर्णस्य अभियुक्तार्थबोधकतया अभीप्सितार्थ सिद्धिः। अन्यतोच्चारणे अर्थस्यापि अन्यथात्वापत्या अनिष्टार्थजनकत्वं स्यात्। तस्मात् स्वराज्य अपराधपरिहाराय शिक्षाग्रन्थः अपेक्षितः। कल्पस्तु शिक्षा कल्पो व्याकरणं निरुक्तं छन्दो ज्योतिषम् इति मुण्डकोपनिषदुक्तरीत्या क्रमेण षण्णाम् अङ्गानाम् अर्थफलं ज्ञानफलं विचार्यते। तत्र शिक्षायाः अध्ययनस्य यत्फलं सः अर्थः विचारितः शिक्षाध्ययनस्य यत्फलं तत् अग्रे कल्पसूत्रस्य अध्ययनफलं विचार्यते। तत्रापि विशिष्य ऋग्वेदभाष्यमिति हेतोः आश्रयणसूत्रस्य यदध्ययनं तेन किं फलं जायते इति विचारः ग्रन्थे कृतः। स च विचारः अस्माभिः श्वः द्रष्टव्यः। यस्य निःश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते